श्रीगणेशाय नमः। अथ महाशास्त्रानुग्रहकवचं प्रारभ्यते। श्रीदेव्युवाच भगवन् देवदेवेश सर्वज्ञ त्रिपुरान्तक प्राप्ते कलियुगे घोरे महाभूतैः समावृते महाव्याधि महाव्यालघोरराजैः समावृते दुःस्वप्नघोरसन्तापैः दुर्विनीतैः समावृते स्वधर्मविरते मार्गे प्रवृत्ते हृदि सर्वदा तेषां सिद्धिं च मुक्तिं च त्वं मे ब्रूहि वृषध्वज। ईश्वर उवाच शृणु देवि महाभागे सर्वकल्याणकारणे महाशास्तुश्च देवेशि कवचं पुण्यवर्धनम् अग्निस्तंभ जलस्तंभ सेनास्तंभ विधायकं महाभूतप्रशमनं महाव्याधिनिवारणं महाज्ञानप्रदं पुण्यं विशेषात् कलितापहं सर्वरक्षाकरं दिव्यमायुरारोग्यवर्धनम् किमतो बहुनोक्तेन यं यं कामयते द्विजः तं तमाप्नोत्य सन्देहो महाशास्तु प्रसादतः। कवचस्य ऋषिर्ब्रह्मा गायत्री छन्द उच्यते देवता श्रीमहाशास्ता देवो हरिहरात्मजः षडङ्गमाचरेत् भक्त्या मात्रया जातियुक्तया ध्यानमस्य प्रवक्ष्यामि शृणुष्वावहिताप्रिये। अस्य श्रीमहाशास्तु कवचस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महाशास्ता देवता। अथ ध्यानम् तेजोमण्डलमध्यगं त्रिनयनं दिव्याम्बरालङ्कृतं देवं पुष्पशरेक्षुकार्मुकलसन्माणिक्यपात्राभयं बिभ्राणं करपङ्गजे मदगजस्कन्धाधिरूढं विभुं शास्तारं शरणं व्रजामि सततं त्रैलोक्यसम्मोहनम्। महाशास्ता शिरः पातु भालं हरिहरात्मजः कामरूपी दृशौ पातु सर्वज्ञो मे श्रुति सदा घ्राणं पातु कृपाध्यक्षो मुखं गौरीप्रियः सदा वेदाध्यायी च मे जिह्वां पातु मे चिबुकं गुरु कण्ठं पातु विशुद्धात्मा स्कन्धौ पातु सुरार्चितः बाहु पातु विरूपाक्षः करौ तु कमलप्रियः भूताधिपो मे हृदयं मध्यं पातु महाबलः नाभिं पातु महावीर कमलाक्षो अवतात्कटिम् अपानं पातु विश्वात्मा गुह्यं गुह्यार्थवित्तमः ऊरू पातु गजारूढो वज्रधारी च जानुनी जङ्घे पाशाङ्कुशधरः
पादौ पातु महामतिः सर्वाङ्गं पातु मे नित्यं महामाया विशारदः इतीदं कवचं पुण्यं सर्वाखौखनिकृन्तनं महाव्याधिप्रशमनं महापातकनाशनं ज्ञानवैराग्यदं दिव्यमणिमादिविभूषितम् आयुरारोग्यजननं महावश्यकरं परं यं यं कामयते कामं तं तं प्राप्नोत्यसंशयः त्रिसन्ध्यं यः पठेद्विद्वान् स याति परमां गतिम् इति श्रीगुह्यरत्नचिन्तामणौ श्रीमहाशास्त्रानुग्रहकवचं सम्पूर्णम्।